வரங்களை அள்ளித்தரும் வாராகி அன்னைக்கு விசேஷமான தேய்பிறை பஞ்சமி இன்று. வராத செல்வத்தை கூட வசியம் செய்து வரச் செய்யும் வாராகி அன்னையின் அதிசக்தி வாய்ந்த ஸ்தோத்திரத்தை இன்றைய பதிவில் பார்க்க போகின்றோம். இன்று பக்தியோடு ஒரு முறை கேட்டாலே உச்சக்கட்ட பலன் கிடைத்துவிடும். பதிவுக்குள்ள போறதுக்கு முன்னாடி இதுதான் முதல் முறையா நம்ம சேனலுக்கு வந்திருந்தா சப்ஸ்கிரைப் பட்டனை கிளிக் பண்ணுங்க. தினந்தோறும் உபயோகமான ஆன்மீக பதிவுகளை பெற நோட்டிபிகேஷன்ல இருக்கிற பெல் ஐக்கானை கிளிக் பண்ணுங்க. இந்த வீடியோவை லைக் பண்ணுங்க. ஓம் அஸ்ய ஸ்ரீ வாராஹி கவசஸ்ய த்ரிலோச்சன ருஷிஹி अनुष्टुप् छन्दः श्री वाराही देवता ॐ बीजं क्लौं शक्तिः स्वाहेति कीलकं मम शत्रुनाशनार्थे ऐश्वर्यप्राप्त्यर्थे जपे विनियोगः। ध्यानं ध्यात्वेन्द्रनीलवर्णाभां चन्द्रसूर्याग्निलोचनां विधिविष्णुहरेन्द्रादि मातृभैरवसेवितां ज्वलन्मणिगणप्रोक्त मकुटामाविलम्बिताम् अस्त्रशस्त्राणि सर्वाणि तत्तत्कार्योचितानि च एतैः समस्तैर्विविधं बिभ्रतीं मुसलं हलं पात्वा हिंस्रान् हि कवचं भुक्तिमुक्तिफलप्रदं पठेत् त्रिसन्ध्यं रक्षार्थं घोरशत्रुनिवृद्धितं पार्ताली मे शिरः पातु घोराही फालमुत्तमं नेत्रे वराहवदना पादु कर्णौ तथाञ्जनी घ्राणं मे रुन्दिनी पादु मुखं मे पादु जम्भिनी पादु मे मोहिनी जिह्वां स्तम्भिनी कण्ठमादरात् स्कन्धौ मे पञ्चमी पादु भुजौ महिषवाहना सिंहरूढा करौ पादु कुचौ कृष्णं मृगाञ्चिता नाभिं च शङ्खिनी पादु पृष्ठदेशे तु चक्रिणी खड्गं पादु च खड्यां मे मेढ्रां पादु च केतिनी कुदं मे क्रोधिनी पादु जघनं स्तम्भिनी तथा चण्डोश्चण्डश्चोरुयुग्मं जानुनी शत्रुमर्दिनी जङ्घाद्वयं भद्रकाली महाकाली च कुल्भयोः पादात्यङ्गुलिपर्यन्तं पादु चोन्मत्तभैरवी सर्वाङ्गं मे सदा पातु कालसङ्कर्षिणी तथा युक्तायुक्तस्थितं नित्यं सर्वपापात् प्रमुच्यते सर्वे समर्थ्य संयुक्तं भक्तरक्षणतत्परं समस्तदेवताः सर्वं सव्यं विष्णोः पुरार्धने सर्वशत्रुविनाशाय शूलिना निर्मितं पुरा सर्वभक्तजनाश्रित्य सर्वविद्वेषसंहतिः वाराही कवचं नित्यं त्रिसन्ध्यं यः पठेन्नरः तथाविधं भूतगणा न स्पृशन्ति कदाचन आपदः ग्रहदोषाश्च सम्भवाः माता पुत्रं यथा वत्सं धेनुः पक्ष्मेव लोचनं तथाङ्गमेव वाराही रक्षा रक्षादि सर्वदा इति ஸ்ரீ ஸ்ரீ வாராகி கவசம் சம்பூர்ணம். நமது ஜாதகத்திலேயே செல்வத்தை பெறும் யோகமே இல்லை என்றால் கூட வராத செல்வத்தை கூட வசியம் செய்து நமக்கு தரக்கூடிய வாராகியின் அற்புதமான ஸ்தோத்திரம் இது. பக்தியோடு இன்று தேய்பிறை பஞ்சமியில் ஒரு முறை கேட்டாலே உச்சக்கட்ட பலன் கிடைக்கும். அப்படிப்பட்ட அற்புதமான சக்தி வாய்ந்த இந்த ஸ்தோத்திரத்தை உங்களுக்கு தெரிஞ்ச எல்லாருக்குமே பகிருங்க. இந்த வீடியோவை லைக் பண்ணுங்க. நாளைக்கு மற்றொரு பதிவில் சந்திப்போம். ஹரி ஓம். மகா பெரியவா போற்றி.